कृतं पापम्। राज्ञः पापं पुरोहित कर्ता च स्त्री कृतं पापम्। पुत्रं पापं पिता तथा स्वभावो न उपदेशेन शक्यते कर्तुमन्यथा। कर्मायत्तं फलं पुंसाम् बुद्धिकर्मानुसारिणी। क्षेत्रे विनश्यति शस्त्रक्षेत्रे कृतं पापं वज्रलेपो भविष्यति। विद्या शस्त्र च शास्त्रं च वैविध्ये प्रतिपत्तये शस्त्रेण रक्षिते जीवे शास्त्र नाश प्रवर्तते। प्रतिशाढ्यं एषः निसर्ग प्रतिपादनम्। शस्त्रं प्रतिशस्त्रं एषः कुरुक्षेत्रस्य संविधान। वनानि दहतः वन्ये काष्ठं काष्ठं समेयताम्। स एव सर्वनाशाय शस्त्रं शस्त्रं समेयताम्। On the bell icon to get regular updates from Venus. For more entertainment, log on and subscribe to www.youtube.com/Venus.